श्री देवता देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्धितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं नामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिगदिन्तिविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदंश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आङ्गमालाधरं शङ्खचक्रायुधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात्सर्वपापघ्नं कद्रुजविषशोधनं श्रीनृसिंहमहावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारविनायनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्राद्रिसंसितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्धितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं नामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिगदिन्तिविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदंश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आङ्गमालाधरं शङ्ख शङ्खचक्रायुधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात्सर्वपापघ्नं कदृजविषशोधनं श्रीनृसिंहमहावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारविनायनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्राद्रिशंसितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्धितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्ता नामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिगदिन्तिविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदंश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आङ्गमालाधरं शङ्खचक्रायुधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये विस्मरणात् सर्वपापघ्नं कदृजविषशोधनं श्रीनृसिंहमहावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारविनायनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्राद्रिशंसितं श्रीनृसिंहं महावीरम् नमामि ऋणमुक्तये देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्धितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्ता नामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिगदिन्तिविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदंश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आङ्गमालाधरं शङ्खचक्रायुधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात्सर्वपापघ्नं कद्रुजविषशोधनं श्रीनृसिंहमहावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारविनायनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्राद्रिसंसितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्धितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं। नामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिगदिन्तिविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदंश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आङ्गमालाधरं शङ्खचक्रायुधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात्सर्वपापघ्नं कदृजविषशोधनं श्रीनृसिंहमहावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारविनायनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्राद्रिशंसितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्धितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्ता नामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादे न दिगदिन्तिविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदंश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आङ्गमालाधरं शङ्खचक्रायुधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात्सर्वपापघ्नं कदृजविषशोधनं श्रीनृसिंहमहावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारविनायनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्राद्रिसंसितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्धितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं नामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिगदिन्तिविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदंश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आङ्गमालाधरं चक्रायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात्सर्वपापघ्नं कद्रुजविषशोधनं श्रीनृसिंहमहावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारविनायनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्राद्रिसंसितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्धितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं नामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिगदिन्तिविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदंश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आङ्गमालाधरं शङ्खचक्रायुधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात्सर्वपापघ्नं कदृजविषशोधनं श्रीनृसिंहमहावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारविनायनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्राद्रिसंसितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्धितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं नामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादे न महता दिगदिन्तिविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदंश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आङ्गमालाधरं शङ्खचक्रायुधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात्सर्वपापघ्नं कदृजविषशोधनं श्रीनृसिंहमहावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारविनायनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्राद्रिशंसितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्धितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानामभयप्रदं नामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिगदिन्तिविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदंश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आङ्गमालाधरं शङ्खचक्रायुधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये विस्मरणात् सर्वपापघ्नं कदृजविषशोधनं श्रीनृसिंहमहावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारविनायनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्राद्रिशंसितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्धितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्ता नामभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिगदिन्तिविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदंश्रीशं दैत्येश्वरविदारणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आङ्गमालाधरं शङ्खचक्रायुधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात्सर्वपापघ्नं कदृजविषशोधनं श्रीनृसिंहमहावीरं नमामि ऋणमुक्तये कोटिसूर्यप्रतीकाशमभिचारविनायनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्राद्रिसंसितं श्रीनृसिंहं महावीरं नमामि ऋण मुक्त श्री नृसिंहरण मुक्ति स्त्रोत्र संपूर्ण प्रिय दर्शकों आज के दिन जो भी इस स्त्रोत्र के ग्यारह पाठ करता है उसका ऋण उतर जाता है प्रभावशाली स्त्रोत्र है यदि आप चैनल में नए हैं तो चैनल को अवश्य सब्सक्राइब करें वीडियो को शेयर करें लाइक करें मिलते हैं एक और वीडियो में जय श्री राम